नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। श्री गुरुभ्यो नमः। हरि ओम। आपदामपहर्तारं दातारं सर्वसंपदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपादमौलिपर्यन्तं गुरूणामाकृतिं स्मरेत् तेन विघ्नाः प्रणश्यन्ति सिद्ध्यन्ति च मनोरथाः। श्रीगुरुभ्यो नमः। हरि ओम। अंतर्जालीय उपन्यासे आगतवद्भ्यः सर्वेभ्यः जिज्ञासुभ्यः विद्वद्भ्यश्च सादराणि अभिनन्दनानि समर्प्यन्ते। अद्य राजकुमारमहोदयेन मम विषयः दत्तः अस्ति रसदोषः इति। तत्र आदौ अलङ्कारशास्त्रस्य किञ्चित् वक्तव्यम्। अद्य संस्कृतमित्युक्ते बहूनां जनानां मनसि वेदाः, उपनिषदः, पुराणानि, कालिदासस्य काव्यानि, इतराणि काव्यानि च स्मृतिपथम् आगच्छन्ति। रामायणमहाभारतादीनि च आगच्छन्ति। परन्तु समेषाम् येषां काव्यानां हार्दं किं मर्म किम् इति विचारयत् एकं शास्त्रं वर्तते। तस्य काव्यमीमांसा इति अपरं नाम इति यद्वर्तते तस्य प्रसिद्धिः जगति नास्ति। अलङ्कारशास्त्रस्य परिचयः प्रायः सर्वेषाम् आवश्यकः इति अहं भावयामि। जगति सत्स्वपि अनेकेषु सन्तोषसाधनेषु जनाः अन्ततो गत्वा रिमोट् स्वीकृत्य दूरदर्शनस्य पुरतः उपविशन्ति। सिनेमा, धारावाही इत्यादिकं श्रोतुमिच्छन्ति, द्रष्टुमिच्छन्ति। तत् कुतः इति विचार्यमाणे अन्यवस्तुभ्यः, अन्यपदार्थेभ्यः अलभ्यमानः कश्चन सन्तोषः, यः चमत्कारः इति अभिधीयते, सः काव्यास्वादनेन जायते। अस्माकं शास्त्रेषु यत् दृश्यकाव्यम् इत्युक्तं तत्सर्वं नाटकम् इति यद् निगदितं रूपकमिति, तत्सर्वम् इदानीं धारावाहिरूपेण, चलच्चित्ररूपेण च दरीदृश्यमानं वर्तते। एवं विद्यमाने सति तत्र बहवः जनाः अनुभवन्ति, किञ्चित् चलच्चित्रं दृष्ट्वा इदं सम्यक् नास्ति, अन्ते सम्यक् नास्ति, सम्यक् अस्ति परन्तु महान् सन्तोषः न जातः, एकवारं द्रष्टुं शक्यते इत्यादि इत्यादि वदन्ति। परन्तु वस्तुतः विचार्यमाणे इदं शास्त्रं तत्र के दोषाः, के गुणाः, बहु सम्यक् वर्तते इत्युक्ते कुतः सम्यक् वर्तते? सम्यक् वर्तते परन्तु महान् सन्तोषः न जातः इत्युक्ते तत्र वैज्ञानिकरूपेण कस्मिन् भागे, कस्मिन् अंशे अत्र दोषः वर्तते इति निरूपयितुं सामान्यजनाः यत् नार्हन्ति, तत्र वैदुष्यं सम्पादयितुम् इदं शास्त्रं साह्यम् आचरति इति अलङ्कारशास्त्र अध्येतॄणां सर्वेषां विद्यार्थिनां विदुषाञ्च मनोगतं भवति। अस्यां पृष्ठभूमौ अहं रसदोषः इति विषये वक्तुम् आरभमाणः। आदौ तत्र बहवः सामान्य संस्कृतछात्राः भवेयुः इत्युक्त्वा अलङ्कारशास्त्रस्य विषये किञ्चित् उक्तवान्। एवम् अग्रेपि प्रास्ताविकरूपेण एकं विषयं वक्तुम् उत्सहे। तत्र काव्यं कथं ज्ञेयं, परिशीलनीयम् इति विषये
अस्मत्प्राचीनैः आलङ्कारिकैः शरीरात्मदृष्टान्तः दत्तः। इदानीं वयं पश्यामः कदाचित् अपघातेन एक्सिडेण्ट् रूपेण कश्चन सम्बन्धी मित्रं वा मृतं चेत् जनाः वदन्ति व्यङ्गो वा साङ्गो वा अवाग् वा सः जीवेत्, सः तेन जीवितेन भाव्यमासीत् इति। एवञ्च यदि जीवः भवति असवः भवन्ति तेनैव कश्चन आनन्दः भवति, सः व्यङ्ग्यो वा भवति। एवञ्च शरीरं भवेत् आत्मा भवेत्, द्वयोः मेलने एव जनानाम् आनन्दः। इदानीं यदा कश्चन मृतः भवति पुराणानाम् अनुसारं तस्य आत्मा 10 दिनपर्यन्तम् अत्रैव कुत्रापि भवति इति ते वदन्ति। परन्तु आत्मा भवति, तेन सह संवादादिकं कर्तुं न शक्यते, कुतः शरीरं नास्ति। एवञ्च यत्र शवः वर्तते आत्मा नास्ति तत्रापि आनन्दः नास्ति, यत्र आत्मा अस्ति शरीरं नास्ति तत्रापि संवादादिकं कर्तुं न शक्यते। यदा शरीर आत्मनोः मेलनं भवति तदा एव आनन्दस्य अवकाशः इति वयं जानीमः। इदानीं सजीवाः बहवः सन्ति, परन्तु आपाततः येषां वस्त्रादिकं बहु समीचीनं वर्तते, हारग्रैवेयादि आभरणादिकं वर्तते, यस्याः स्त्रियः अलङ्कारैः साक्षात् क्षिप्रम् आकर्षकता भवति। ओ पश्यतु भोः सा कथं वर्तते, अयं कथं विराजते इत्यादि इत्यादि वदामः। यदा बहुकालपर्यन्तं तेषां संस्तवः परिचयः भवति तदा केवलम् अलङ्काराः भवन्ति चेत् न प्रयोजनं, किन्तु तेषां गुणाः कीदृशाः, गुणैः एव तेषां व्यक्तित्वम् अभिवर्धते। भोः सः आपातरमणीयः, अन्ते किमपि नास्ति इत्यादि इत्यादि वयमेव वदामः। एवञ्च आपाततः अलङ्काराः आवश्यकाः, तदनन्तरं गुणाः आवश्यकाः। एवं कस्यचन पुरुषस्य व्यक्तित्वम् इत्युक्ते तत्र देहः, अलङ्काराः, आत्मा इति भवति, गुणाश्च भवन्ति। इदं भावयामः, कस्मिंश्चित् शौर्यं वर्तते, शौर्यमिति गुणः कथं अथवा कया वृत्त्या केन वर्तनेन अभिव्यज्यते। सः शत्रूणां पुरतस्तिष्ठति चेत् सः खड्गमुद्घाट्य तिष्ठति। वात्सल्यगुणः खड्गमुद्घाटनेन न व्यज्यते। एवञ्च तत्र वर्तनं भिन्नम्, एवञ्च गुणानुसारं वर्तनं भिन्नं भिन्नं भवति। एवञ्च न केवलं गुणाः आवश्यकाः किन्तु तदभिव्यक्त्यर्थं वर्तनानि आवश्यकानि। एवं शरीरात्मनोः सम्बन्धसन्दर्भे इमे अंशाः अस्माकं मनसि यदा आगच्छन्ति एवमेव काव्ये एते सर्वे अंशाः सन्ति। शब्दार्थौ शरीरस्थाने स्तः, अलङ्काराः शब्दालङ्काराः उपमादयः सन्ति, अर्थालङ्काराः उपमादयः, शब्दालङ्काराः प्रासः यमकः इत्यादयः भवन्ति। गुणाः माधुर्यम्, ओजः, दीप्तिः, प्रसादः इति त्रयः गुणाः भवन्ति। एवं तेषां वृत्तिः इति पदसङ्घटनरूपाः बह्व्यः वृत्तयः भवन्ति वर्तनवत्। तत्र आत्मस्थानीयं किम् इत्यस्य अन्वेषणम् एकसहस्रमानपर्यन्तं जातं भरतमुनिना। यद्यपि नाट्यशास्त्रे उद्घाटितमासीत्, परन्तु तत् केवलं नाट्ये इति मन्वानाः दृश्ये श्रव्ये च काव्ये कः आत्मा इति बहु अन्विषन्तः आसन् आलङ्कारिकाः। 1,000 वर्षानन्तरं काश्मीरदेशीयेन आनन्दवर्धनेन ध्वन्यालोकनामके ग्रन्थे उद्घाटितं यत् काव्यस्यात्मा ध्वनिः व्यङ्ग्यार्थः। यत्र काव्ये व्यङ्ग्यार्थः भवति तत् काव्यं जनानां बहु चमत्कारं जनयति इति सिद्धान्तः कृतः। स च व्यङ्ग्यार्थः त्रिधा भवितुमर्हति: रसः, अलङ्कारः, वस्तु च इति। साररूपेण वक्तव्यं चेत् कविना यत् वक्तव्यम् इति वर्तते तत् सर्वं न शब्देन वक्तव्यं, न वाच्यवृत्त्या वक्तव्यं, किन्तु श्रोतॄणां द्रष्टॄणां मनसि ते भावाः ते विषयाः यथा स्फुरेयुः तथा
वातावरणस्य चित्रणमेव कविना कार्यम्। शब्दैः अर्थैश्च विवक्षितः अर्थः विवक्षिताः भावाः व्यज्याः भवेयुः। यस्मिन् काव्ये बहवः विषयाः विद्यन्ते तत् काव्यम् उत्तमोत्तमं भवति इति अलङ्कारशास्त्रसिद्धान्तस्य सारः वर्तते। तत्र व्यङ्ग्य अर्थेषु ये त्रयः भागाः सन्ति, रसः, अलङ्कारः, वस्तु इति, तत्र रसस्य बहु प्राधान्यं वर्तते। अद्यापि भारते एव रससिद्धान्तः उच्यते। रससिद्धान्तस्य विषये अस्माभिः बहु द्रष्टव्यं वर्तते। अहम् अस्माकं छात्राणां बहुधा वदामि, अलङ्कारछात्राः मध्ये रात्रे उत्थापिताः यदि रससूत्रं वदतु इति पृच्छ्यन्ते तदा ते वक्तुं पारयेयुः, तस्य व्याख्यानं पारयेयुः। अलङ्कारशास्त्रस्य हृदय अवगमने भरतमुनेः एकं सूत्रं रससूत्रम् इति प्रसिद्धं वर्तते। तदस्माभिः अवश्यं ज्ञातव्यं, तस्य एकम् उदाहरणमपि ज्ञातव्यं। तदनन्तरं रसदोषाः के इति विषयम् अहं प्रविशामि। तत्र सूत्रं वर्तते, विभावानुभाव व्यभिचारि संयोगात् रसनिष्पत्तिः इति। अत्र सामान्यतः विभाव अनुभाव व्यभिचारि एतेषां त्रयाणां संयोगात् रसः निष्पद्यते इति आपाततः भाति, परन्तु तत्र विभावे आलम्बनविभावः उद्दीपनविभावः इति द्वयं वर्तते। एवञ्च चत्वारि जातानि, चतुर्णामेषां स्थायिभावेन सह संयोगः यदा जायते तदा रसनिष्पत्तिः रसानुभवः भवति इति अस्य सूत्रस्य आशयः। सामान्यतः अस्य वर्णनं करणीयं चेत् अस्माकं मनसि संस्काररूपेण 9 प्रधानभावाः एवं 33 इतरे भावाः सन्ति। यथा अस्माकं मनसि हासः वर्तते, इदानीं न हसामः। अस्माकं मनसि शोकः वर्तते, इदानीं न शोचामः। यदा हासस्य सन्दर्भः भवति तदा संस्काररूपेण विद्यमानः हासः बहिरभिव्यज्यते, सः हास्यरसत्वेन गीयते। वस्तुतः लोके यद् हास्यं भवति तत् केवलं हास्यं, रसः तदा एव भवति यदा शब्दार्थद्वारा उपस्थाप्यते, कविकर्मणा उपस्थाप्यते, तदा एव रसत्वं, न लोके रसस्य अनुभवः इति सिद्धान्तः भवतु। एवञ्च तत्र ये 9 प्रधानभावाः सन्ति ते स्थायिभावाः इति कथ्यन्ते, ते अन्तः वर्तन्ते। यदा किञ्चित् काव्यं दृश्यते तदा तत्र कश्चन नायकः भवति, नायिका भवति, कश्चन सन्दर्भः भवति। इदानीं युद्धस्य सन्दर्भः इति भावयामश्चेत् कश्चन पराक्रमी राजा वर्तते नायकः, सः दुष्टान् दमयितुम् उद्युक्तः अस्ति। एवञ्च तद्गतशौर्यं, तद्गतपराक्रमः, वीरता इदानीम् अभिव्यक्तुं सन्नद्धः वर्तते। तद्गत उत्साहः इति कश्चन यः भावः वर्तते तस्य विषयाः भवन्ति शत्रवः। एवञ्च राज्ञः वर्णनं जातं, तत्र शत्रवः अग्रे तिष्ठन्ति, युद्धभूमिः वर्तते, शत्रवः बहवः सन्ति, सः तस्य पक्षीयाः अल्पाः सन्ति। एतस्मिन् सन्दर्भे यदि बहु सम्यक् कविना युद्धस्य उपस्थापनं कार्यते तदा अस्माकं हृदयमपि विस्तृतं भवति, तदेव दीप्तिः इति कथ्यते। हो हो इति वयं तत्र तल्लीनाः भवामः, वीररसम् अनुभवामः। एवञ्च तत्र किं किं वर्तते इति भरतमुनिः कथयति इति चेत्, नायकगतस्य उत्साहस्य आलम्बनं विभावः इति कथ्यते। विषयाः तत्र शत्रवः सन्ति, एवञ्च आलम्बनविभावः। उद्दीपनविभावः इति भवति युद्धस्य सन्दर्भः, एते अल्पाः सन्ति, शत्रवः बहवः सन्ति, कष्टपरिस्थितिः वर्तते, तदापि एतेन महता शौर्येण युद्धं कृतम् इति वर्ण्यते चेत् इतोपि तस्य उत्कर्षः भवति। एवञ्च उद्दीपनविभावः वर्तते। अनुभावः इति भावे सति तम् अनुसृत्य किं किं भवति तत्सर्वम् अनुभावः। नटनम् इति यत् कथ्यते तत्सर्वं
एवम् इदानीं शौर्यं वर्तते चेत् सः किं करोति? एवं मुखे अवनमय्य सा तिष्ठति वा? न, सः अत्युत्साहेन सर्वान् प्रति उद्युक्तः भवति इत्यादि इत्यादि। तत् यत् नटनं वर्तते सर्वम् अनुभवाः मध्ये मध्ये सञ्चारिभावाः भवन्ति। केवलम् उत्साहः एव न भवति, तत्र सोऽपि हतः भवति, कष्टं भवति, शोकः भवति, दुःखं भवति, पुनः कस्यचन साहाय्यं तत्र भवति, दैवानुग्रहः भवति इत्यादि इत्यादि बहवः मध्ये भावाः भवन्ति। एतेषां सर्वेषां मेलनं नाम मनसि अनुभवेन तत्र रसानुभवः भवति इति अलङ्कारशास्त्रस्य अयं सिद्धान्तः रससूत्रेण वर्णितः अस्ति। अस्य एकं प्रसिद्धम् उदाहरणं दृष्ट्वा अनन्तरम् अहं रसदोषविषये वदामि। अमरुशतकम् इति अमरुकवेः 100 श्लोकाः सन्ति। तत्र एकं प्रसिद्धं पद्यमिदं शून्यं वासगृहं विलोक्य शयनादुत्थाय किञ्चित् शनैः निद्रा व्याजमुपागतस्य सुचिरं निर्वर्ण्य पत्युर्मुखं विस्रब्धं परिचुम्ब्य जातपुलकाम् आलोक्य गण्डस्थलीं लज्जा नम्रमुखी प्रियेण हसता बाला चिरं चुम्बिता इति अस्य श्लोकस्य अत्यद्भुतं व्याख्यानं साहित्यदर्पणस्य लक्ष्मीव्याख्याने कृतं वर्तते। संस्कृत साहित्यस्य यस्य भागस्यापि सः छात्रः अध्यापकः भवतु, साहित्यदर्पणस्य कांश्चन अंशान् लक्ष्मीव्याख्यानसहितान् सः पठेत् इति मम अनुभवः। अत्यद्भुतं व्याख्यानं भवति। अस्मिन् श्लोके नवदम्पत्योः वृत्तान्तः वर्ण्यते। प्राक्काले अद्यापेक्षया अल्पे वयसि विवाहः सम्भवति स्म। सा काचित् बालवधूः इदानीं यौवने आगता अस्ति, महतीं लज्जाम् अनुभवति। तां सा पतिः नितान्तम् अनुनयन् आसीत्, परन्तु सा सर्वदा प्रागेव गच्छति स्म, पृष्ठतः एव भवति स्म। प्राक्काले गृहे गुरुजनाः अपि बहवः भवन्ति स्म। एकस्मिन् दिने किं जातम् इति अस्मिन् श्लोके उच्यते। शून्यं वासगृहं, सर्वे गुरुजनाः बहिर्गतवन्तः। शयनात्, शयनस्य उल्लेखः वर्तते। शयने सः पतिः एकत्र मुखं कृत्वा शयितः अस्ति, इयमपि शयिता अस्ति। इयं किं कृतवती? शयनादुत्थाय, शनैः उत्थाय, यथा वलयादिशब्दः हारादिशब्दः न भवेत् तथा मन्दम् उत्थाय सः पत्युः समीपं गतवती। सः निद्राव्याजमुपागतस्य, सः अपि महान् धूर्तः इत्येव वक्तव्यम्। इयं किं करोति एतादृशसन्दर्भे इति द्रष्टुमेव सः अनिद्रालुः अपि निद्रितवान् इव नाटकं कुर्वन् आसीत्। इयं तन्नाटकं न ज्ञातवती, तस्य वञ्चनं न ज्ञातवती। सः तस्य समीपं गतवती। सुचिरं निर्वर्ण्य पत्युर्मुखं, बहुकालपर्यन्तं पत्युः मुखं दृष्टवती। एतावत्पर्यन्तं तया तावत्पर्यन्तं पत्युः मुखं न दृष्टं लज्जया। इदानीम् अद्य बहु कालपर्यन्तं दृष्टं, महान् आनन्दः अनुभूतः। अनन्तरं विस्रब्धं, तस्याः विश्वासः आसीत्, अयं नूनं निद्रितवान् अस्ति, गाढं निद्रितवान् अस्ति, अहं किं करोमि? तस्याः मनसि चुम्बनेच्छा आगता। परिचुम्ब्य चुम्बनं कृतवती तस्य कपोले। सः तावत्पर्यन्तं निद्रालुः इव आसीत् खलु। तस्य कपोले जातपुलकाम् आलोक्य गण्डस्थलीं, कश्चन हासः जातः, तत्र रोमाञ्चः उत्पन्नः, किञ्चित् मुख्यविकारः जातः। तदा एषा ज्ञातवती, अयो अहं प्रकृतीयं मयि, अहं गृहीता अस्मि, मम कृत्यम् अनेन ज्ञातम् इति
लज्जा नम्रमुखी स्थिता तदा प्रियेण हसता बाला चिरं चुम्बिता। सः तस्याः पतिः तस्याः प्रीतिम् अनुभवन् अत्यन्तं सन्तोषेण हसन् आगत्य तां गाढम् आलिङ्गितवान् इत्यादि अस्मिन् पद्ये उच्यते। अत्यन्तं रमणीयं पद्यं, किमपि अनौचित्यं नास्ति। अत्र यदि वयं पश्यामः, इदं पद्यं बहु रिच् वर्तते। यथा बहु ड्रै फ्रूट्स् स्थाप्यते चेत् मिष्टम् अत्यधिकं सम्पन्नमिति कथ्यते, तथा अत्र बहवः अंशाः सन्ति। तत् अलङ्कारशास्त्रदृष्ट्या यत् इदानीम् अस्माभिः रससूत्रं दृष्टं, तद्दृष्ट्या अस्य परिशीलनं क्रियते चेत् अत्र नायकः नायिका च वर्तते। नायिकायाः नायके या रतिः प्रीतिः सा अत्र प्रधानतया भासते। तस्य आलम्बनं विषयः भवति नायकः, एवञ्च आलम्बनविभावः आगतः। उद्दीपनविभावः सः सन्दर्भः गृहं, तत्रापि शून्यं गृहं, शयनप्रकोष्ठः, उद्दीपनविभावः भवति। इदानीम् अनुभावाः, भावम् अनुसृत्य यद्यद् भवति तत्सर्वम् अनुभावः इति कथ्यते। अत्र अनुभावाः बहवः सन्ति। एवं सञ्चारिभावाः, मध्ये मध्ये आगच्छन्तः भावाः, ते के इत्युक्ते अत्र पश्यामश्चेत् केचन वाच्याः अनुभावाः सञ्चारिभावाश्च सन्ति, केचन व्यङ्ग्याः सन्ति। तत्र पश्यन्तु, रतिः इति भावः वर्तते। अत्र सा न वाच्या अस्ति, किन्तु सा व्यङ्ग्या अस्ति। समग्रश्लोकेन रतिः व्यङ्ग्या भवति। रतेः अनुभावः कस्मिंश्चित् पुरुषे अथवा कस्याञ्चित् स्त्रियां रतिः भवति चेत् रतिभावम् अनुसृत्य किं किं भवति? अत्र दर्शनेच्छा व्रणिता, प्रीतिः अस्ति चेदेव दर्शनेच्छा भवति। औत्सुक्यं द्रष्टव्यम्, उत्सुकता, तत्र चुम्बनेच्छा च। एवञ्च रतेः अनुभावाः अत्र त्रयः सन्ति। तत्र दर्शनेच्छा इति या अनुभावरूपेण वर्तते, दर्शनेच्छायाः अनुभवः पुनः वर्तते। लक्ष्मीव्याख्याने वर्णितमस्ति बहु सुन्दररूपेण, उत्थानम् अभिसर्पणञ्च। दर्शनेच्छा भवति चेत् तत्रैव उपविशति च वा, सा उत्तिष्ठति, अत्र तिष्ठिता उत्स्थिता, एवम् अभिसर्पणं कृतवती। एवञ्च दर्शनेच्छायाः अनुभावः वर्तते। लज्जा तु कण्ठतः कथिता भावः। लज्जायाः अनुभावः समीपगमने शनैस्त्वं। यदि लज्जा न भवति, निर्लज्जा भवति, तदा वेगेन गच्छति। अत्र तु तथा नास्ति। मुग्धा नायिका, इयं प्रौढा नायिका चेत् वेगेन गच्छति, मुग्धा, अतः शनैः गच्छति। एवं सा विलोकितवती इति इत्येव वर्तते। यदि तं सन्दर्भं वयं मनसि कल्पयामः, तत्र के भावाः भवितुमर्हन्ति? विलोकनेन शङ्का, अयं किं शयितवान् वा न इत्यादि शङ्कारूपभावः। उत्थानेन चपलताभावः। चिरं दृष्टवती इत्यनेन सुप्तो वा न वा इति सन्देहः, सन्देहेन पुनः वितर्कः इति भावः। विस्रब्धम् इत्यनेन निद्रानिश्चयेन हर्षः। यद्यपि तत्र हर्षं प्राप्तवती इति नास्ति, परन्तु एतत् सर्वं व्यज्यते तत्र। परिचुम्बनेन औत्सुक्यं, मुखनमनेन पुनः लज्जा भवति। तस्याः यः विस्रम्भः आसीत् तस्य बाधः वर्तते अग्रे, जातपुलकाम् आलोक्य गण्डस्थलीम् इत्यनेन। विस्रम्भस्य बाधेन, नाम भावबाधेन पुनः अतिशयः चमत्कारः, अतिशयितः चमत्कारः वर्तते। सः उद्दीपनविभावः भवति। एवं अनुभावसञ्चारिभावानां विषये अयं श्लोकः अत्यन्तं सम्पद्भरितः वर्तते। एतेषां सर्वेषां परिशीलनं यदा पाठकानां श्रोतॄणां मनसि भवति, तदा रसस्य अनुभवः भवति इत्ययं विषयः अलङ्कारशास्त्रदृष्ट्या अस्माभिः अवलोकनीयः। इदमपि उच्यते, यस्य हृदये एते भावाः, रतिभावो वा
अत्र वर्णिताः बहवः भावाः संस्काररूपेण न सन्ति, तस्य अनेन श्लोकेन कोऽपि चमत्कारः न जायते। यथा कश्चन बालः यस्य रतिः इदानीमपि न उद्गतं, सः इदं पद्यं शृणोति चेत् तेन शृङ्गाररसस्य अनुभवः न प्राप्यते। अतः सरस्वत्यास्तत्त्वं कविसहृदयाख्यं विजयते इति अभिनवगुप्तः वदति। कस्यापि काव्यस्य आस्वादनार्थं कविः निर्माणपर्यन्तम् आवश्यकः, तदनन्तरम् अनुभवार्थं सहृदयः आवश्यकः। कवेः कृतेः साफल्यं सहृदयानां पठनेन दर्शनेन च भवति इति। एवञ्च सहृदयता, कवेः मनसि यावन्तः भावाः सन्ति, यावन्तः विचाराः सन्ति, तत् सदृशभावाः विचाराः येषां मनसि वर्तन्ते ते सहृदयाः भवन्ति। सहृदयाः काव्यं सम्यक् अनुभवन्ति इति अलङ्कारशास्त्रस्य दृष्टिः वर्तते। इदमपि रसदोषनिरूपणप्राक् अस्माभिः द्रष्टव्यं यत् अत्र रसशब्देन अलङ्कारशास्त्रे रस्यते इति रसः इति व्युत्पादनेन न केवलं नवरसाः गृह्यन्ते, किन्तु सर्वेपि भावाः तेपि व्यञ्जनया भासन्ते। सर्वेपि भावाः, भावोदयः, भावशान्तिः, भावसन्धिः, भावशबलता अत्यन्तं रमणीयाः एते विषयाः प्रत्येकम् उदाहरणसाहित्येन द्रष्टव्याः भवन्ति। एतादृशाः बहवः ये अंशाः सन्ति, एते सर्वे रसशब्देन गृह्यन्ते। एवञ्च इदमेव पद्यं मनसि कृत्य विचारयामश्चेत् अत्र तस्याः मनसि गाढप्रेम आसीत्, तस्याः औत्सुक्यमासीत्, दर्शनेच्छा आसीत् इत्यादि कण्ठतः वदति चेत् इदं स्वारस्यं न भवति। तत्सर्वम् अत्र अभिव्यक्तम्, अभिव्यञ्जितम्। अतः इदं पद्यं मुख्यं भवति, रसः एतादृशः भवति। इदानीं रसदोषः इति विषये वयं प्रविशामश्चेत् तत्र सर्वेषु अलङ्कारसम्बन्धिग्रन्थेषु काव्यनिरूपणसन्दर्भे काव्यं नाम किं, काव्यप्रभेदाः के, काव्यस्य आत्मा कः, काव्यस्य गुणाः के, एवं काव्यस्य दोषाः के इति काव्यसम्बन्धिनाम् अङ्गानां निरूपणावसरे दोषाणामपि निरूपणं बहु विस्तरेण कृतं दृश्यते। अहं प्रधानतया साहित्यदर्पणस्थम् एवं रसगङ्गाधरस्थं च विषयम् आश्रित्य इमं विषयं प्रस्तौमि। तत्र साहित्यदर्पणे दोषत्वं, दोषलक्षणं किम् इति कथनावसरे रसापकर्षकाः दोषाः। काव्यपठनावसरे अथवा नाटकादिदर्शनावसरे यस्य अनुसन्धानेन सहृदयानां मनसि रसस्य भङ्गः भवति, रसस्य अपकर्षः भवति, ते सर्वे दोषाः इति कथ्यन्ते इति। तत्र रसभङ्गः, रसदोषः इत्युक्ते किम् इति सन्दर्भे सः रसगङ्गाधरकारः वदति, तत्र पानावसरे तत्र यदि सिकता भवति तदा क्लेशः भवति। यद्यपि पानके रुचिः वर्तते, बहवः शर्करादिकं वर्तते, आस्वादनं क्रियते, परन्तु मध्ये मध्ये यन्नावश्यकं तद् आगच्छति चेत् यथा अरुन्तुदता भवति, मरुमणि काचन व्यथा भवति, तथा रसभङ्गे सति भवति सहृदयानां मनसि। रसभङ्गस्य कर्तारः सर्वे अंशाः दोषाः इति कथ्यन्ते इति तेषां लक्षणं। तत्र दोषः पदे दोषाः, पदांशे दोषाः, अर्थे दोषाः, वाक्ये दोषाः, एवं रसे दोषाः इति पञ्चतः दोषाः निरुक्ताः सन्ति। रसदोषाः इति अन्ते वर्तन्ते। तत्र आहत्य 14 रसदोषाः साहित्यदर्पणे उल्लिखिताः सन्ति। एवं रसगङ्गाधरेपि प्रायः बहवः दोषाः वर्णिताः सन्ति। तत्र अत्यन्तं प्रधानः दोषः कः इत्युक्ते, अन्यालोककारेण उक्तम्, अनौचित्यात् ऋते नास्ति रसभङ्गस्य कारणम्
प्रसिद्ध औचित्यबन्धस्तु रसस्य उपनिषत् परा। रसस्य उपनिषत् रहस्यं किमित्युक्ते अनौचित्यं न भवेत् इति। यस्य रसस्य निरूपणाय तस्य आस्वादनं कारयितुं कविः उद्युक्तः, तस्य सर्वे उचिताः अंशाः एव तेन पुरतस्थापनीयाः, न अनुचिताः अंशाः इति अस्य श्लोकस्य आशयः। अग्रे अस्य उदाहरणं वयं पश्यामः। इदानीं चतुर्दश ये दोषाः सन्ति तेषां यथाशक्ति निरूपणं पश्यामः। तत् प्रथमदोषः भवति रसस्योक्तिः स्वशब्देन। यदि कोऽपि ताम् उद्वीक्ष्य कुरङ्गाक्षीं रसो नः कोऽप्यजायत, कश्चन वदति मित्रस्य समीपे, तां दृष्ट्वा मम रसः अजायत इति, अथवा चन्द्रमण्डलम् आलोक्य शृङ्गारे मग्नमन्तरं, चन्द्रमण्डलदर्शनेन मम मनः शृङ्गारे मग्नम् इति। शृङ्गारशब्दः रसशब्दश्च यत्र प्रयुक्तः तत्र रसस्य अनुभवः न भवति इति अलङ्कारसिद्धान्तः। अलङ्कारसिद्धान्ते परमप्रमाणं भवति सहृदयानाम् अनुभवः, साक्षी एव। अतः बहु विस्तृतरूपेण बहूनां काव्यानाम् अवलोकनेन च आलङ्कारिकाः इदं निश्चितवन्तः यत् रसः न कदापि शक्तिवृत्त्या वक्तव्यः। तत्र व्यङ्ग्यार्थः त्रिविधः वर्तते। तत्र यत् अलङ्कारः वस्तु इति द्वितीय-तृतीय-प्रभेदौ स्तः, तयोः वाच्यीकरणमपि सम्भवति, व्यङ्ग्यीकरणमपि सम्भवति, परन्तु रसः न कदाचिदपि वाच्यः भवति। वाच्यः भवति चेत् को दोषः? मम शृङ्गारः उत्पन्नः इति कोऽपि वदति चेत् किं भवति इत्युक्ते, तत्र जगन्नाथः वदति, यत्र विभावाजाभिः अभिव्यक्तस्य रसस्य स्वशब्देन अभिधानं तत्र को दोषः? साक्षात् वा अनन्तरम् अनुभूतस्य स्वशब्देन कथनं भवति चेत् को दोषः इति चेत्, व्यङ्ग्यस्य वाच्यीकरणे सामान्यतो वमनाख्यदोषस्य वक्ष्यमाणत्वात्। वमनं कोऽपि वान्तम् अश्नाति वा? न अश्नाति। अतः यदेकवारं भुक्तं तदन्तः एव भवेत्। एवं अन्तः एव आस्वाद्यं भवति, रसादिकं न कदापि वाच्यं भवति। एवं तस्य न्यायशास्त्रदृष्ट्या सः परिष्कारं करोति, आस्वाद्य तावच्छेदकरूपेण प्रत्यय अजनकतया रसस्थले वाच्यवृत्तेः कापि एककल्पत्वेन विशेषदोषत्वाच्च इति। इदानीं रसः आस्वाद्यः भवति, तत्र आस्वाद्यदावच्छेदकं रसे किञ्चित् रूपं वर्तते, तद्व्यक्तित्वम्। इदानीं रसः इति शब्दश्रवणेन रसस्य आस्वाद्यता न भवति। यदा कविकर्मणा व्यञ्जनाव्यापारेण रसः उपस्थितः भवति तदा एव तस्य आस्वाद्यत्वं भवति। एवञ्च आस्वाद्यतावच्छेदकरूपेण प्रत्ययजनकत्वं शब्दस्य वाच्यवृत्तेः नास्ति, किन्तु व्यञ्जनावृत्तेः एव वर्तते। अतः कदापि रसस्य वाच्यीकरणं न करणीयम्। एवं स्थायिभावस्य व्यभिचारिभावस्य च वाच्यीकरणम् अत्यन्तम् अनिवार्यता नास्ति चेत् न करणीयं। यावत् शक्यं तस्य व्यक्तीकरणमेव भवेत्। इदानीं सा अत्यन्तं हर्षम् अनुभूतवती इति वक्तव्यं चेत् तदा हर्षेण इति न वक्तव्यं, तस्याः नयने फुल्ले इति वर्णनं करणीयं। नाम हर्षस्य यः अनुभवः वर्तते तस्य चित्रणं करणीयं, तेन हर्षः जातः इति अनुभवन्ति जनाः। एवञ्च यथा श्रोतारः स्वयं मनसि परिकल्पयेयुः तथा कविना चित्रणीयम् इति। एवञ्च तत्र वाच्यीकरणं न करणीयम् इति त्रयः इमे दोषाः। स्वशब्देन रसस्य उक्तिः, स्वशब्देन स्थायिभावस्य उक्तिः, रसस्य व्यभिचारिभावस्य नाम सञ्चारिभावस्य स्वशब्देन उक्तिः इति समानाः एते दोषाः। अग्रे यद्यपि एतेषां सर्वेषां विशेषतः रसदोषाणाम् अवलोकनसन्दर्भे वयम् अद्यतन
सिनेमा प्रपञ्चस्य लक्ष्यतां सम्भावयितुम् अर्हामः। कुतः इत्युक्ते यथा आदौ मया उक्तं तत्र सम्यक् नास्ति इति यत् अनुभवामः तत्र एतादृशदोषाः भवन्ति। तत्र पश्यन्तु, परिपन्थिरसाङ्गस्य विभावादेः परिग्रहः। इदानीं कश्चन रसः स्वीकृतः अस्ति, तस्य चित्रणं कविना करणीयं। रसेषु विरोधः भवति, अस्य रसस्य विरोधी रसः इति। यथा शृङ्गाररसस्य शान्तरसः विरोधी। शृङ्गारे रतिः स्थायिभावश्चेत् शान्तरसे वैराग्यं स्थायिभावः। यः विरक्तः भवति तस्य शृङ्गारः न रोचते, तस्मै शृङ्गारः न रोचते। एवञ्च शृङ्गारशान्तयोः विरोधः वर्तते। शृङ्गारस्य सन्दर्भे न कदापि शान्तरसस्य अङ्गानि आनेयानि। एकम् उदाहरणं दीयते, मानं मा कुरु तन्वङ्गी। कचित् प्रिया क्रुद्धा वर्तते, कोपयुक्ता वर्तते, तयाः अनुनयः करणीयः अस्ति प्रियेण। कुर्वन् अस्ति, मानं कोपं मा कुरु तन्वङ्गी इति। तत्र किं वक्तव्यं तेन? तत्र अनुनयार्थं कोपकारणस्य परिमार्जनं करणीयं, सन्तोषः क्षमायाचनम् इत्यादिकं करणीयं। परन्तु अयं किं कृतवान्? ज्ञात्वा यौवनमस्थिरम्। तत्र यौवनस्य प्रतिक्षणम् अस्माभिः सन्तोषः अनुभवितव्यः अस्ति। जीवनम् अत्यन्तं क्षणिकं वर्तते, तत्रापि यौवनमस्थिरं वर्तते। समयस्य व्यर्थतां न गमयतु इति शान्तरसस्य अङ्गं सः उल्लिखति चेत्, कविना एवं निबन्धः क्रियते चेत् तत्र शृङ्गाररसस्य भङ्गः भवति। अतः परिपन्थिरसाङ्गस्य विभावादेः, विरोधिरसस्य विभावादेः चित्रणं न करणीयम् इति। एवं तत्र कष्टेन यदि विभावादीनां कल्पना करणीया भवति, सः दोषः इति पञ्चमदोषः। एवं अयं शृङ्गारस्य चित्रणं करोति वा अन्यरसस्य चित्रणं करोति वा इति यथा संशयः न स्यात्, तथा स्पष्टतया वर्णनं करणीयम्। एकम् उदाहरणं सारस्यकरं दीयते। परिहरति रतिं मतिं लुनीते स्खलति तरां परिवर्तते च भूयः। एकस्याः स्थितिः अत्र वर्ण्यते। विशेषतः तत्र शृङ्गारे विप्रलम्भशृङ्गारः, क्षम्यतां, विप्रलम्भ शृङ्गारे यदि सः विरहः दीर्घकालिकः भवति, तदा पुरुषाणां स्त्रीणां वा अवस्थायां महत् परिवर्तनं भवति। तत् संस्कृतकाव्येषु बहु वर्णितं वर्तते। तत्र एकं, यदि सः दीर्घकालं विरहिणी भवति तदा परिहरति रतिं, सा कुत्रापि इदानीं रतिः जाता, मतिं लुनीते, मननबुद्धिः जाता, स्खलति तरां, शय्यायां पुनः पुनः परिवर्तनं करोति, हा विषमा दशा अस्य सञ्जाता इति। यद्यपि इदं शृङ्गाररसस्य विषयः भवति, परन्तु यदि सा करुण शोकम् अनुभवति, तदापि इयं स्थितिः भवितुमर्हति। यदि तस्याः प्रियः मृतः, तदापि इयमेव स्थितिः भवितुमर्हति। अतः यथा तत्र अन्यरसस्य प्रसक्तेः अवकाशः एव न स्यात्, तथा वर्णनं करणीयम् इति वर्तते। अग्रे केचन दोषाः सन्ति। प्रायः अस्माभिः अद्यतन चलच्चित्रादिषु एते दोषाः पौनःपुन्येन दृश्यन्ते। तत्र पश्यन्तु, अकाण्डे प्रथनं यथा इति। अकाण्डे प्रथनम् इति दोषः। नाम यदा अवसरः न भवति तदा तस्य प्रथनं विस्तारः क्रियते। सत्यं वीररसस्य उद्बोधनार्थं फैटिङ्ग् इत्यादिकम् अपेक्षितं, परन्तु यदि किं कुर्वन्ति, एकं चलच्चित्रं चेत् 5 युद्धानि भवेयुः, फैटिङ्ग्स् भवेयुः, 5 तत्र गीतानि भवेयुः इति मनसि कृत्य
यत्र कुत्रापि स्थापयन्तु अनावश्यकरूपेण अकाण्डे प्रथनं तस्य युद्धस्य फैटिङ्ग् असहजरूपेण तस्य विस्तारः क्रियते न च अनवसरे प्रथनं क्रियते छेदः क्रियते वस्तुतः समीचीनः विषयः सम्यक् इदानीं परिपोषणम् इति एकः शब्दः प्रयुज्यते तस्य पोषणं न जातं पूर्णतया अनुभवः न जातः तदा एव छेदः क्रियते सामान्यतः चलच्चित्राणाम् अन्ते सम्पूर्ण अनुभवः यथा न स्यात् तथा एव यद्यपि कस्यचन पुरुषस्य साधने बहवः सहायकाः भवन्ति परन्तु अन्ते तेषाम् उल्लेखः एव न क्रियते पूर्णता नानुभूयते एवं छेदः क्रियते पुनः पुनः दीप्तिः वस्तुतः अद्य सायङ्काले दूरदर्शनादिषु टीवी माध्यमेषु याः धारावाहिन्यः भवन्ति तत्र अयं दोषः भवति पुनः पुनः दीप्तिः एक एव विषयः पुनः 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 यः 5 निमेषेषु दर्शनीयः सः 15 निमेषेषु दर्श्यते तत्र किं क्रियते पुनः पुनः दीप्तिः क्रियते झक् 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 इति तत्र कश्चन भावः भवति भवतु नाम तस्य पुनः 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 दर्शनं पुनः पुनः दीप्तिः क्रिकेट् पन्द्यावलेः यदि हैलैट्स् अस्माभिः दृश्यते तत् हैलैट्स् दर्शकानां मनसि किं भवति अग्रे अग्रे अल्पे काले सर्वं द्रष्टव्यमिति भवति तत्रापि यदि 3 वारं 4 वारं पुनः पुनः दर्श्यते तदा छे इति मनसः अरुन्धुता भवति ते पुनः पुनः दीप्तिः इति भवति एवम् अङ्गिनः अननुसन्धानम् इदानीं रसानाम् अनुभवसन्दर्भे पुनः पुनः अङ्गी यः प्रधानपात्रं भवति प्रधानपुरुषः प्रधानस्त्री वा तासां पुनः पुनः उल्लेखः करणीयः भवति सः अत्र कदाचित् न क्रियते चेत् तदापि दोषः भवति अत्र सर्वत्र अस्माभिः द्रष्टव्यं ते प्राचीननाटककर्तॄणां नाटकानि अत्र उदाहरणतया दोषस्य उदाहरणतया स्वीकृतवन्तः अङ्गिनः अननुसन्धानम् इत्यत्र रत्नावल्यां चतुर्थाङ्के बाभ्रव्यागमने सागरिकायाः विस्मृतिः इति एकस्मिन् फ्रेम् मध्ये यत्र नायिका भवेत् सा न भवति चेत् सः दोषः इति अत्यन्तं सूक्ष्मः अयं दोषः भवति अनङ्गस्य कीर्तनं यथा यः प्रकृतरसस्य अङ्गं भवति तस्य कीर्तनं न करणीयं कर्पूरमञ्जरी इति नाटके राजनायिकयोः स्वयं कृतं वसन्तस्य वर्णनमनादृत्य बन्दिवर्णितस्य प्रशंसनम् इति उदाहरणं दत्तमस्ति तत्र प्रधानतया पोषणं करणीयम् औचित्यानुसारेण उपपात्राणां पोषणं करणीयं तत्र व्यत्यासः न करणीयाः इति एवं दर्पणे केचन दोषाः वर्णिताः सन्ति तत्र अनौचित्यमपि भवति इदानीं रसगङ्गाधरे ताः केचन दोषाः अस्माभिः अवश्यं द्रष्टव्याः तत्र सः रसगङ्गाधरस्य प्रथमानने रसनिरूपणानन्तरम् एकं विषयम् अस्ति एतेषां परस्परं कैः विरोधः कैरपि अविरोधः इति एतदस्माभिः अवश्यं ज्ञातव्यम् इदानीं कयोश्चित् रसयोः विरोधः नास्ति यथा वीरशृङ्गारयोः इदानीं शृङ्गाररसस्य सन्दर्भः प्रिया प्रियतमा च उभौ मिलित्वा उद्याने गतवन्तौ तदा तत्र दुष्टाः आगताः अयं तान् सर्वान् प्रत्य पलायितवान् तेषां पलायनं कारितवान् तैः इति वर्ण्यते चेत् शृङ्गारस्य वीरेण सह सम्यक् मेलनं भवति पोषणं भवति ओ तस्याः रीतिः अधिका भवति ओ अयं महावीरः वर्तते इति एवं वीरस्य शृङ्गारवर्णनं शृङ्गारस्य वीरयोजनं बहु सम्यक् भवति शृङ्गारहास्ययोः वयं पश्यामः शृङ्गारप्रधानचित्रयोः यदि हास्यं भवति उचितं हास्यं तदा बहु समीचीनं भवति एवं वीर अद्भुतयोः सः तादृशः वीरः
एवम् अद्भुतं सम्पन्नं भवति, अद्भुततया युद्धं कृतवान् भवति तयोः मेलनं। वीररौद्रयोः महापराक्रमी सः अत्यन्तं क्रुद्धः, रौद्र तत्र क्रोधः प्रधानः स्थायीभावः, तयोः मेलनं भवति। इदानीम् एतेषां मेलनं न भवति, पश्यन्तु, शृङ्गारबीभत्सयोः नाम प्रिययोः तत्र सञ्चरणं भवति, तत्र कस्यचन प्राणिनः मरणं जातं बीभत्सरूपेण, तस्य आन्तरादिकं बहिरागतं, तद्दृश्यं ताभ्यां दृष्टम् इति वर्ण्यते चेत् शृङ्गारस्य विच्छेदः भवति। इति च शृङ्गारबीभत्सयोः मेलनं न भवति। शृङ्गारकर्णयोः तयोः प्रेम वर्ण्यते, एकस्य अथवा एकस्याः मरणं जातम् इति वर्ण्यते चेत् शृङ्गारस्य अनुभवः न भवति। वीरभयानकयोः, वीरः महापराक्रमी परन्तु सः भयम् अनुभूतवान्, तयोः मेलनं भवति। शान्तरौद्रयोः, शान्तः सः मुनिसदृशः क्रोधं कृतवान्, न सम्भवति। एवं नवरसेषु कयोश्चित् रसयोः मेलनं भवितुम् अर्हति, कयोश्चित् रसयोः मेलनं भवितुं नार्हति। इदानीं सामान्यतः अयं दोषः भवति, ययोः मेलनं न भवेत् तयोः मेलनं क्रियते चेत् दोषः, ययोः मेलनं करणीयं तत् न क्रियते चेत् परिपोषः न भवति। एवं स्थितिः वर्तते। यदि इमं विषयं मनसि कृत्य वयं चलच्चित्रादिकं पश्यामः तर्हि अनयोः घटनयोः नास्ति मेलनम्, औचित्यं नास्ति, विरोधः वर्तते, अतः अत्र अस्माकं मनसि खेदः जायते इत्यादि इत्यादि परिशीलयितुं शक्यते। अत्यन्तम् अपूर्वः अयं विषयः वर्तते। इदानीं रसगङ्गाधरकारेण उक्तम् अन्यं विषयं पश्यामः, सः वदति अयं विरोधः परिहर्तुं शक्यते। इदानीं केनचित् कविना वीरस्य भयानकस्य च चित्रणं करणीयं वर्तते इति भावयामः, कर्तुं शक्यते। अयि भोः उक्तं वीरभयानकयोः विरोधः वर्तते, तत्र अयं विषयः विचारणीयः। विरोधः द्विविधः वर्तते, एकः स्थितिविरोधः, अपरः ज्ञानविरोधः इति। इदानीं वीरभयानकयोः विरोधः वर्तते इत्युक्ते तस्य अर्थः कः इत्युक्ते, यस्मिन् पुरुषे वीररसस्य चित्रणं क्रियते तत्रैव भयानकस्य चित्रणं क्रियते चेत् दोषः भवति। अपरः विरोधः अस्ति ज्ञानविरोधः इति। नाम एकस्य रसस्य ज्ञानानन्तरं विरुद्धरसस्य ज्ञानं न भवेत्। अर्थात् रसस्य चित्रणं जातम्, एकस्य मुनेः अत्यद्भुततया वर्णनं कृतं, तदनन्तरम् अग्रे एव शृङ्गारस्य चित्रणं क्रियते चेत् ज्ञानविरोधः भवति। एवं स्थितिविरोधः ज्ञानविरोधः इति विरोधः, रसविरोधः द्विविधः वर्तते। तत्र किं करणीयं? स्थितिविरोधः आलम्बनव्यत्यासेन स्थितिविरोधः परिहर्तुं शक्यते। तस्य अभिप्रायः कः इत्युक्ते, इदानीम् अयं श्लोकः परिशील्यताम्। कुण्डलीकृतकोदण्डदोर्दण्डस्य पुरस्तव, हे राजन्, यदा भवान् युद्धभूमिं गत्वा कोदण्डः धनुः सः ऋजुः भवति, भवान् तावत् तत् पूर्वम् आकर्षितवान्, तत् कुण्डलीकृतं तद्धनुः कुण्डलाकारेण जातं, नाम तावत् तस्य आकर्षणं कृत्वा यदा भवान् युद्धं कृतवान् तदा सिंहस्य पुरतः हरिणाः इव भवतः शत्रवः सर्वे पलायिताः इति वर्ण्यते। च पूर्वार्धे वीररसः वर्तते, उत्तरार्धे भयानकरसः वर्तते, परन्तु तयोः विरोधः न स्फुरति। यदि यः एव वीरः सः एव भयमापन्नः इति वर्ण्यते तदा दोषः। अत्र किं कृतं? राज्ञी वीरस्य चित्रणं कृतं, शत्रुषु भयानकस्य चित्रणं कृतम्। एवं क्रियते चेत् तदा विरोधः परिहृतः भवति इति अत्यन्तम् अपूर्वः अयं विषयः।
एवं ज्ञानविरोधः। इदानीं शृङ्गारस्य चित्रणं नाटकेषु महानाटकेषु बहवः रसाः भवन्ति, बहूनि पात्राणि भवन्ति, ऋषयः भवन्ति, कामिनः विलासिनः भवन्ति। एकस्मिन् काव्ये तयोः मेलनमेव न भवेत् वा? तर्हि किं करणीयम्? इदानीं शान्तरससन्दर्भस्य अनन्तरं झटिति शृङ्गारप्रसङ्गः न आनेयः। मध्ये उदासीनरसस्य वर्णनं करणीयम्। तदा अर्थात् इदानीं शृङ्गारस्य अद्भुतस्य विरोधः नास्ति, शान्तस्य अद्भुतस्य विरोधः नास्ति। अतः शान्तानन्तरम् अद्भुतस्य कस्यचित् पदार्थस्य सन्दर्भस्य सङ्गतेः वा उल्लेखनं कृत्वा तदनन्तरं शृङ्गारस्य चित्रणं क्रियते चेत् सः विरोधः अपगतः भवति। शान्तः मुनिः वर्तते, तस्य सः आश्रमं गतवान्, अनन्तरम् अत्यद्भुतं किञ्चित् सङ्गीतं श्रूयमाणं भवति। कोऽयं भोः अथवा काय्यम् एवम् अद्भुततया गायति इति तत्र अद्भुतरसे सामाजिकान् नीत्वा तदनन्तरं शृङ्गारः चित्र्यते चेत् तदा विरोधः न भवति। एवं रसविरोधः एवं परिहर्तुं शक्यते। सः तदेव वदति, रसान्तरस्य अविरोधिनः सन्धिकर्तुरिव अन्तराले अवस्थाने द्वितीयः ज्ञानविरोधोऽपि परिहृतः भवति इति। अपरमेकम् उदाहरणं दीयते तेन, शृङ्गारस्य करुणस्य च अत्र समावेशः जातः। शृङ्गारकरुणयोः यद्यपि विरोधः वर्तते, एवं वीरस्य सुराङ्गनाभिराश्लिष्टाः व्योम्नि वीराः विमानकाः विलोकन्ते निजान् सर्वे श्लोकाः, सर्वाणि पद्यानि जगन्नाथेनैव रचितानि भवन्ति, परन्तु एतत् छायारूपेण बहवः श्लोकाः संस्कृतसाहित्ये उपलभ्यन्ते। केचन योधाः युद्धे पराक्रमेण युध्यन्तः मरणं प्राप्ताः, वीरस्वर्गं प्राप्तवन्तः। तेषां स्वर्गं नेतुं, तान् स्वर्गं नेतुम् उपरितः विमानमागतं। तत्र अप्सरस्त्रियः सन्ति, ताः एतान् वीरान् विमाने उपवेशितवन्तः। ते ऊर्ध्वं गच्छन्ति। इदानीं तेषां स्थितिः तत्र वर्ण्यते, व्योम्नि वीराः विमानकाः। अनेन किं ज्ञायते, ते वीराः मरणं प्राप्य वीरस्वर्गं गच्छन्तः सन्ति। तत्र अधः ते निजान् देहान् विलोकन्ते। निजान् देहान्, स्वेषां देहान् पश्यन्ति। तत्र किं जातं, देहानां भक्षणार्थं फेरुनार्यः, जम्बुकनार्यः आगताः, बहवः प्राणिनः तत्र आगताः तस्य भक्षणार्थम्। एवञ्च अत्र बीभत्सरसः वर्तते। प्रथमपादे सुराङ्गनाभिराश्लिष्टाः इति शृङ्गारस्य उल्लेखः वर्तते। अप्सरस्त्रीभिः सह ते गच्छन्तः सन्ति, ते प्रीत्या एतेषां स्वागतं कृतवन्तः इत्यादिरूपेण तत्र शृङ्गारस्य उल्लेखः आदौ प्राप्तः। अनन्तरं वीराः विमानकाः इति वीरस्वर्गस्य उल्लेखः जातः। अनन्तरं बीभत्सरसस्य उल्लेखः जातः। स्वेषामेव देहाः, तेषामेव दर्शनम् एतैः क्रियते। एवञ्च तत्र पश्यन्तु, शृङ्गारस्य आदिमपादे अन्तिमभागे बीभत्सस्य च निवेशनं यत् कृतं कविना, तत्र केनापि सामाजिकेन अनौचित्यं न दृश्यते। कथं, कुतः इत्युक्ते, मध्ये वीराः विमानकाः इति वीररसस्य उल्लेखः जातः अस्ति। एवञ्च ते पराक्रमेण युद्धे मरणं प्राप्य वीरस्वर्गं गच्छन्तः इदं दृष्टवन्तः इति। अनेन सः विरोधः अपगतः। यदि भूमौ ते एतादृशं दृष्टवन्तः इति उच्यते, पराक्रमे युद्धे पतितः
प्राणिनः आगतान् दृष्ट्वा बहु व्यथाम् अनुभूतवान् इत्यादि इत्यादि वर्ण्यते चेत् तद् अनुचितं भवति। परन्तु अत्र औचित्यम् अपगतं बीभत्सयोः अन्तराले वीररसस्य आदानेन इति उदासीनरसवर्णनेन विरोधः परिहर्तुं शक्यते इति। अपरः एकः उपायः वर्तते रसविरोधपरिहारार्थम् अङ्गाङ्गिनोः उल्लेखः क्रियते चेत् इदानीं समप्रधानभावेन द्वयोः रसयोः मेलनं विरुद्धरसयोः मेलनं भवितुं नार्हति, परन्तु एकः अङ्गीरसः प्रधानः रसः वर्तते, अपरः अङ्गं भवति। अङ्गमित्युक्ते प्रधानस्य निष्पत्त्यर्थं साहाय्यकम् आचरमाणः अयं रसः। तत्र उदाहरणं दीयते। एकः प्रियः, तस्य पुरतः मृता नायिका वर्तते, नायिकायाः शरीरं वर्तते, तां पश्यन् सः विलापं कुर्वन् अस्ति। एवञ्च अयं कस्य रसस्य सन्दर्भः? मरणमस्ति। मरणेन तु शोकः भवति, शोकस्थायिभावकः भवति करुणरसः। एवञ्च करुणरसः अत्र प्रधानः वर्तते। अत्र अङ्गरूपेण शृङ्गारः आगतः अस्ति। पश्यन्तु, शृङ्गारकरुणयोः विरोधः वर्तते, परन्तु अङ्गाङ्गित्वेन प्राप्तिः अत्र वर्तते। कथम् इति चेत् सः तस्याः शरीरं पश्यन् विलपन् प्राचीनां घटनां स्मरति। यदाहं भवतः गृहम् आगतवान्, भवत्पितुः गृहम् आगतवान्, तदा भवती एवं कृतवती इति प्रत्युद्गता सविनयं सहसा सखीभिः स्मेरैः स्मरस्य सचिवैः सरसावलोकैः भवती कथम् आगतवती मां द्रष्टुं, सखीभिः सह विनयेन आगतवती, भवता दृष्टिः अवलोकनानि यानि आसन् स्मरस्य सचिवैः मन्मथ सहायकैः मन्मथमित्रभूतैः अवलोकैः नाम तेषु अवलोकनेषु तावती प्रीतिः आसीत्, आकर्षकता आसीत्, मादकता आसीत्। तादृशरूपेण या भवती आगती माम् अद्य मञ्जुरचनैः वचनैश्च बालेः लेशतोऽपि न कथं वद सत्करोषि। तद्दिने सत्कृतवती, बहु वाक्यानि उक्तवती, तत्सर्वं तस्मिन् दिने कृतवती, अस्मिन् दिने कुतः न क्रियते भवत्या इति विलापं सः कुर्वन् अस्ति। अत्र यद्यपि तस्य करुणं चित्रयितुं बहुधा विलापः कर्तुं शक्यते, अत्र कविना किं कृतं? प्राक्कालीन शृङ्गारस्य उल्लेखः कृतः। इदानीं तेन किं जायते? करुणस्य प्रकर्षः जायते। यावत् प्राचीनानि सुन्दराणि दिनानि स्मर्यन्ते तावत् दुःखम् अधिकं जायते इति अस्माकम् अनुभवः वर्तते। एवञ्च अत्र प्रधानस्य करुणस्य परिपोषणार्थं शृङ्गारः आगतः। यदि समानकालीन शृङ्गारकरणयोः चित्रणं क्रियते तदा दोषः भवति, परन्तु प्राचीनस्य उल्लेखः क्रियते। इदानीम् अस्मिन्नेव सन्दर्भे सः तस्याः शरीरं दृष्ट्वा तत्र शरीरमेव आलिङ्गितवान्, शरीरमेव चुम्बितवान् इत्यादि वर्ण्यते चेत्, यद्यपि तत् शृङ्गारस्य अङ्गान्येव कविना उल्लिखितानि भवन्ति, परन्तु समानकालीनशृङ्गारकरणयोः विरोधः भवति, अङ्गत्वं न भवति। परन्तु प्राचीनस्य शृङ्गारस्य उल्लेखः नाम स्मर्यमाणायाः घटनायाः उल्लेखः क्रियते इति चेत् सः शृङ्गारः अत्र करुणस्य अङ्गं भवति, अङ्गाङ्गिभावेन स्थितिः भवति चेत् तदा दोषः न भवति। एवम् एकस्मिन् प्रधाने अङ्गिनि विरुद्धौ द्वौ अङ्गे भवतश्चेत् तदापि दोषः न भवति इति तत्रापि बहूनि उदाहरणानि दत्तानि। तत्र अन्ते तेन इदम् उक्तं यत् मया आरम्भेपि उल्लिखितम्, अनौचित्यम् अत्यन्तं प्रधानं विरोधकं भवति रसानां,
तत्र अनौचित्यं परिहरणीयम्। अनौचित्यस्य बहुधा विवरणं वर्तते। देश अनौचित्यं, कालानौचित्यं, पात्राणां प्रकृतिः या भवति, या परिसरः भवति, या कालः भवति, यस्मिन् सन्दर्भे भवति, तदा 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 तेषां तेषां वेषादिकं यद् भवति तदनुगुणतया एव वर्णनं करणीयं। यदि चलच्चित्रे कश्चन दरिद्रः इति वर्णितः, दरिद्रः इति सन्दर्भः दृश्यते, परन्तु कदाचित् सः अत्यन्तं बहुमूल्यं वेषं धरति इति चिन्त्यते चेत् विरोधः भवति। परन्तु स एव वदति तदपि अनौचित्यं परिहर्तुं शक्यते यदि सः मनसि कल्पयते इत्युक्त्वा बहुमूल्यवेषं धरति चेदपि विरोधः परिह्रियते। एवञ्च अनौचित्यं भवति, अनौचित्यस्यापि परिहारोपायाः सन्ति इति तेषामपि वर्णनं सः कृतवान् अस्ति रसगङ्गाधरे। एवं केवलं ग्रन्थद्वये विद्यमानानां विषयाणां मध्ये केचन अंशाः मया उपस्थापिताः सन्ति। अलङ्कारशास्त्रस्य ये पद अर्थादिदोषाः सन्ति तदपेक्षया रसदोषाणां विषयः अत्यन्तं प्रधानः भवति। वस्तुतः ग्रन्थेषु अयम् अन्तिमः विषयः भवति, परन्तु अद्य अप्लिकेशन् दृष्ट्या रसदोषः अत्यन्तम् उत्तमः विषयः अस्ति। अलङ्कारशास्त्रस्य परिचयं ये कारयितुम् अथवा कर्तुम् इच्छन्ति ते अवश्यम् इमं भागं पश्येयुः इति मम अभ्यर्थना वर्तते। एवं शास्त्रजिज्ञासूनां रसिकानां पुरतः एवं कश्चन विषयः प्रस्तोतुं वाराणसीस्थजनैः अवकाशः प्रदत्तः। संस्कृतशौर्यम् इति फेस्बुक् विभागेन अयम् अवकाशः प्रदत्तः इति सर्वेषां तेषाम् अहं कृतज्ञताम् आविष्कुर्वन्